श्रीकृष्णपरब्रह्मणे नमः। श्रीमद्भगवद्गीता अष्टादशोऽध्यायः मोक्षसंन्यासयोगः। श्रीभगवान् उवाच नियतं सङ्गरहितम् अरागद्वेषतं कृतम् अपलप्रेप्सुना कर्म यत्तत् सात्विकमुच्यते। यत्तु कामेप्सुना कर्म साहङ्कारेण वा पुनः क्रियते बहुलायासं तद्राजसमुदाहृतम्। अनुबन्धं चयं हिंसाम् अनपेक्ष्य च पौरुषम् मोहादारभ्यते कर्म यत्ततामसमुच्यते। मुक्तसङ्गोऽहंवादी धृत्युत्साहसमन्वितः सिद्ध्यसिद्ध्यो निर्विकारः कर्ता सात्विक उच्यते। रागी कर्मफलप्रेप्सुः लुब्धो हिंसात्मको शुचिः हर्षशोकान्वितः कर्ता राजसः परिकीर्तितः। अयुक्तः प्राकृतः शब्दः शठो नैष्कृतिकोलसः निषादी दीर्घसूत्री च कर्ता तामस उच्यते। बुद्धेर्भेदं धृतेस्सैव गुणतस्त्रिविधं शृणु प्रोच्यमानमशेषेण पृथक्त्वेन धनञ्जय। प्रवृत्तिं च निवृत्तिं च कार्याकार्ये भयाभये बन्धं मोक्षं च या वेत्ति बुद्धिः सा पार्थ सात्विकी। यया धर्म अधर्मं च कार्यं च अकार्यमेव च अयथात्वत्प्रधान जानाति बुद्धिः सा पार्थ राजसी। अधर्मं धर्ममिति या मन्यते तमसा वृता सर्वार्था विपरीतां च बुद्धिः सा पार्थ तामसी। ॐ इति श्रीमद्भगवद्गीता उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे मोक्षसंन्यासयोगो नाम अष्टादशोऽध्यायः। हरे राम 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 हरे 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 कृष्ण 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 हरे हरे। हरि ओं तत्सत्। कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृतिस्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि। अच्युतं केशवं रामनारायणं वासुदेवं परं रामचन्द्रं भजे। हरे राम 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 हरे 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 कृष्ण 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 हरे हरे।